पञ्चम्यर्थविचारः अत्र निर्दिष्टः अस्ति. अत्र पञ्चमी विभक्तेः कः अर्थः इत्यत्र ध्रुवमपाये अपादानम् इति सूत्रेण अपादानसंज्ञा उक्ता. यत्र अपादानसंज्ञा भवति तत्र अपादाने पञ्चमी इति सूत्रेण पञ्चमी विभक्तिः भवति. यथा ग्रामात् आयाति इति उदाहरणं भवति. अत्र चैत्रः ग्रामात् आयाति इति स्वीकर्तव्यं. तत्र चैत्रग्रामयोः विभागः जातः. तत्र विभागाश्रयः भवति चैत्रः, अनाश्रयः भवति ग्रामः. अतः ग्रामस्य अपादानसंज्ञायाम् अपादाने पञ्चमी इति सूत्रेण पञ्चमीभक्तिः भवति. अत्र ध्रुवपदार्थः कः इति कश्चित् विचारः अस्ति. तदनन्तरं ध्रुवग्रहणम् आवश्यकं वा नावश्यकम् इति विषये ध्रुवग्रहणं नावश्यकम् इति शब्दकौस्तुभे दीक्षितवर्याः वदन्ति. ध्रुवग्रहणम् आवश्यकम् इति शब्देन्दुशेखरकारः नागेशः वदति. अत्र भाष्ये विचारः कथं वर्तते इति चेत् भाष्ये ध्रुवग्रहणं न प्रत्याख्यातम्, अतः ध्रुवग्रहणम् अत्र अपेक्षितमेव इति एते विचाराः अत्र भवन्ति. एतान् विचारान् क्रमेण अहम् अत्र उपस्थापयामि.